प्रियप्रेक्षकाः नमस्ते। अत्र त्रिग्रहयोगचर्चामेव अहं करोमि। अत्र त्रिग्रहयोगे केन्द्रग्रहाः आदित्यः, बुधः, शनिश्च भवन्ति। तेषां संयोगे जातः पुमान् अथवा नरः कीदृशः भवति, अस्य स्वभावविशेषाः कीदृशाः भवति इत्येव अहं चर्चामत्र करोमि। प्रथमम् अहं श्लोकं पठामि। क्लीवश्चोरो देष्यः सर्वजितो बन्धुभिः परित्यक्तः सौरादित्येन्दुसहितैः एकस्थैर्जायते पुरुषः। एके तिष्ठतीति एकस्थः। एकराश्यां एते ग्रहाः तिष्ठन्ति तत्समये एकस्थैः एकस्थः एके तिष्ठतीति एकस्थः तैः एकस्थैः तिष्ठन्ति तत्समये कीदृशयोगः अत्र भविष्यति इति नरस्य अथवा एतत् योगव्यक्तेः योग अनुभवः कीदृशः भवति एव अत्र कल्याणवर्मा सारावल्यां सूचयति। सः मनुष्यः क्लीबः भवति। क्लीबः इत्यस्य शिखण्डी भवति इत्यर्थः। सः नपुंसक प्रकृतिः भवति। अस्मिन् लोके सर्वत्र अद्य ग्रामे नगरे च क्लीबजनान् द्रष्टुं शक्यन्ते। पुरातन अथवा पौराणिककाले मेट्रोपोलिटन् नगरेषु बेङ्गलूर्, मुम्बै, दिल्ली तत्समये क्लीबानां प्राधान्यं महत्तररूपेण आसीत्। तत्र विवाह समये ते तत्र आगच्छन्ति, नृत्यं कुर्वन्ति, अनुग्रहं दत्तश्च भवन्ति। तत्समये जनाः तान् धनवस्त्रादीन् दत्त्वा स्वीकुर्वन्ति च। अधुना ट्रैन् यानवेलायां ईदृशः जनाः आगत्य भीषणरूपेण च धनं समार्जयन्ति। केरळराज्ये अपि ते आगच्छन्ति। अधुना एर्णाकुलं, त्रिशूर् देशेषु ट्रैन् यात्रा मध्यायाम् एतान् जनान् द्रष्टुं शक्यन्ते। ते एव क्लीबाः। शिखण्डी इति नाम्ना ते विख्याताः भवन्ति। महाभारते युद्धस्य गतिः पूर्णतया शिखण्डिना एव परिवर्तनं कृतः आसीत्। अत्र भीष्मपितामहः शिखण्डिना सह नाहं युद्धं करोति इति प्रतिज्ञां कुर्वाणः आसीत्। शिखण्डेः दर्शनपरमेव भीष्मः अत्र अर्जुनस्य शस्त्रेण निपतितः आसीत्। अतः क्लीबः इत्यस्य अर्थं भवन्तः विजानन्ति इत्यहं मन्ये। पुनश्च सः मनुजः चोरः भवति। चोरयति इति चोरः। सः चौर्यकर्मणि व्यावृतः भवति। सः तस्करः भवति इत्यर्थः। पुनः सः द्वेष्यः भवति। सः सर्वेषां विरोधकारी भवति। जनाः जनमेनं विरोधं कुर्वन्ति इत्यर्थः। पुनः सः सर्वजितः भवति। सः सर्वैः जितः अस्ति। सः परैः जितः अस्ति इत्यर्थः। पुनः सः बन्धुभिः परित्यक्तः भवति। सः स्वबान्धवसम्बन्धिभिः त्यक्तः भवति इत्यर्थः। पुनः सः अतः एषः योगः त्रिग्रहयोगः अत्यन्तं सहायकरं न भवति। अत्र सुयोगाः अत्र द्रष्टुं न शक्यते। अत्र ग्रहाणां दौर्बल्यम् अस्ति चेत् योगस्य अस्य
तीव्रता अपि योगजातः अनुभवेत् च। धन्यवादः।